अस्मिन् संदर्भे अहं प्रतिदिनेऽपि च तिरुपति संस्कृतविद्यापीठे प्रार्थनाश्लोकः एकः यः यदस्ति तं स्मरामि। सः श्लोकः एव इदानीं राजीवलोचन महोदयैः उक्तस्य सारः। यं सैवा समुपासते शिव इति ब्रह्मेति वेदान्तिनो बौद्धा बुद्ध इति प्रमाणपटवः कर्तेति नैयायिकाः अरहन्नित्य तथैति शासनरताः कर्मेति मीमांसकाः स्वयंभो विदधातु वाञ्छितफलं त्रैलोक्यनाथो करिः। अयं श्लोकः हनुमन्नाटके दृश्यते। अस्य हनुमन्नाटकस्य कर्ता साक्षात् हनुमान् इति च तत्र दृश्यते। तादृक्श्लोकः एव पंडित मधुसूदन ओझा महोदयैः अपि अस्मिन् शारीरिकविमर्शे ग्रन्थे 14 प्रकरणे दर्शनशास्त्राणां विरोधाभासनिरासः इति ब्रह्ममीमांसायां दर्शनशास्त्राणां परस्परविरोधपरिहारः कृतः। विरोधाभासः इति विरोधवत् आभासः। इतः पूर्वमेव आचार्यैः उक्तं मया श्रुतं च हेतुवत् आभासः हेत्वाभासः इति यथा तद्वत् विरोधवत् आभासः। यथार्थतः विरोधः न परन्तु तद्वत् आभासन्ते तावदेव। नाम सर्वं तु सत्यमेव। भिन्न भिन्न पंथाः सन्ति परन्तु गम्यं तु एकमेव। एकस्यैव आत्मनः संस्थाभेद विज्ञानात् आत्मा नानात्वरूपात्तौ दार्शनिकानामपि तत्र आत्मनिरूपणे विरोधाभासः अज्ञानमूलकाः एव अविदुषां भासन्ते। ये अविदुषाः सन्ति तेषां तु न भासन्ते परन्तु न तु विरोधाः। तेषां विरोधानां निरोधः कृतः एव। अहं मन्ये इत्थं च भिन्नं भिन्नम् आत्मानं व्याचक्षणानां दर्शनशास्त्राणाम् आपाततः विरोधाः दृश्यन्ते परन्तु तत्र इयम् आत्मनां भिन्नत्वप्रतिपत्तिः आपातरमणीया एव। भिन्नतया दृश्यन्ते आत्मनः नानात्वं परन्तु आत्मनः एकत्वं। परमात्मा एक एव विविध भूतेषु जीवेषु एक एव तत्र प्रतिबिम्बो भवति। वस्तुतस्तु संस्था प्रतीत्या उपादानपरतया स्थानं संगच्छते। सर्वाणि इमानि दर्शनतन्त्राणि सर्वाणि अपि च अस्माकं मधुसूदन ओझा महोदयैः उक्तेऽस्मिन् ग्रन्थे तत्त्वोऽयं विषयः 14 प्रकरणम् इति। अस्मिन् प्रकरणे लौकायतिका लोकं शैवाः शिवमिच्छयैव विश्वसृजम् भागवताः सप्रकृतिं विष्णुं पश्यन्ति विश्वकर्तारम्। वैशेषिकः प्रजापतिम् आत्मानं पूरुषं सांख्यः अथ वेदांती पश्यति ब्रह्मैव आत्मानम् अस्य विश्वस्य तद्ब्रह्मणः स्वरूपं विज्ञातुं प्रयतमानेन मीमांसा सूत्राणां तात्पर्यं भूयसा आलोच्यम्। कर्म ब्रह्म प्रतिपादकः वेदः। पूर्वोत्तर भागद्वयात्मके वेदे पूर्वभागे कर्म विचारः क्रियते उत्तरभागे ब्रह्म विचारः क्रियते। आहत्य पूर्वमीमांसा उत्तरमीमांसा इति पूर्णमीमांसायां
కర్మణ బ్రహ్మ ఆరాధ్యతే ఇత్యుక్తే భగవదారాధనమేవ వేదస్య పరమార్థః ఇది జ్ఞాయతే. తముద్దిశ్య వివిధ దర్శనేషు వివిధ దర్శనాకారాः వివిధ ప్రకారైः వదంతి. తేషాం అభిప్రాయాः తావత్పర్యంతమేవ పరిమితాः భవంతి. పరంతు ఏతత్ సర్వం సత్యమేవ. నిర్విశేష ఆత్మా వేదాంత దర్శనే ఇత్యుక్తవంతః. పరమాత్మా నిర్గుణః ఇది శ్రూయతే. నిర్గుణः శబ్దस्य అర్థः కः? గుణరహితः ఇది न, हेयप्रत्यनीकः. हेयप्रत्यनीकः नाम हेयगुणरहितः इत्यर्थः. निर्विशेषः इत्युक्ते परमात्मानं विहाय कोऽपि विशेषः नास्ति इत्युक्ते सर्वेपि विशेषाः परमात्मनि विद्यन्ते, अतः सविशेषः. निर्विशेषः इत्युक्ते कोऽपि परमात्मानं विहाय अन्यः रूपेण विशेषः नास्ति. सर्वेपि विशेषाः परमात्मनि एव सन्ति, अतः सविशेषात्मकं ब्रह्म परमात्मा इति ज्ञायते. नैष निर्विशेषः इत्युक्तः अत एव च पुरुषत्वेन इष्यते. असीमत्वात् पुरुषस्य पुरावच्छन्नतया पुरतः सीमितत्वात् तत् एकमेव अद्वितीयं ब्रह्म. एकस्मिन् राज्ये राजा अद्वितीयः इत्युक्ते तस्मिन् राज्ये राजा एक एव अस्ति इत्यर्थः न. बहवः सन्ति, मन्त्रिः, अमात्याः, सेनाधिपतयः, भटाः, पौराः बहवः सन्ति. परन्तु राजा अद्वितीयः इत्युक्ते यदा राज्ञा तुल्यः वा राज्ञः अधिको वा कोऽपि नास्ति इत्यर्थः. तद्वत् स परमात्मा अद्वितीयं. परमात्मनः समानः कोऽपि नास्ति, परमात्मनः अधिकः कोऽपि नास्ति इत्यर्थः. स एष निर्विशेषः इत्यर्थः. निर्विशेषशब्दस्य अर्थः कः? स एव, सः भगवान् एव इति वेदान्तशास्त्रार्थः. महेश्वरः पुरुषः आत्मा सेश्वर सांख्यदर्शने. सांख्यदर्शने स खलु एष निर्विशेष एव मायाबलोदयात् मायाबलोपाधि अवच्छेदेन प्रहितो भूत्वा निर्गुण एव सन्मयं सन् चिदात्मा मायामितायां पुरी वसन् पुरुषो नामाख्यायते इति श्रूयते. स एव पुरिसेते इति पुरुषः, पुरुषनोति इति पुरुषः. इति पुरुषशब्देन उच्यते परमात्मा. स एक एव पुरुषः. स्त्रीप्रायमितरं जगत्. इतरजीवाः सर्वेपि स्त्रीप्रायाः एव. परमात्मा एक एव पुरुषः. सः त्रिविधः, महेश्वरः, ईश्वरः, जीवश्चेति इति. सहस्रविधैः जीवाः बहवः सन्ति, परन्तु माया महामाया उपाधिकं महाविश्वस्य एकतया तद्विश्वाभिव्यापिनः पुरुषस्य अनेकत्वसम्भवात्. तदेव उक्तं च श्वेताश्वतरोपनिषदि. यस्मात् परं नापरमस्तिञ्चित् यस्मान्नाणीयो न ज्यायोऽस्ति किञ्चित् वृक्ष इव स्तब्धो दिवि तिष्ठत्येक एकः तेन इदं पूर्णं पुरुषेण सर्वम् इति. विराट् पुरुषस्य रूपवत् सर्वं परमात्मनि एव स्थितम्. इदं सर्वं यत् अयम् आत्मा ब्रह्मा. What is this all? That is the soul. The soul is God. सर्वम् इति महाविश्व अखिल प्रदेश अभिप्रायं भाव्यम्. ईश्वरः पुरुषः आत्मा सेश्वर सांख्यदर्शने इति तृतीये. अत्र
एकस्मिन् महेश्वरे एव अनेकतया उपपन्नः अपि सप्तविधः सप्तविस्तारकायो विभुः एक एव उपपद्यते। विविधशरीरेषु विद्यमानेऽपि एक एव भगवान् इति यथा भवति, एक एव जीवः यथा विविधजन्मसु विविधरूपाणि धरन्ति, तद्वत् परमात्मा एव नानाविधरूपेण प्रकाशते। तत्र योगपातञ्जलसूत्रम् उच्यते। तत्र ईश्वरः ईश्वरः इति किमर्थम् उच्यते इत्युक्ते ईश्वरशब्दस्य अर्थः स्पष्टमुच्यते योगपातञ्जलसूत्रे। क्लेशकर्मविपाकाशयैः अपरामृष्टः पुरुषविशेषः ईश्वरः। अयं पुरुषः एव ईश्वरः। तद्विश्वम् उपजीवति। एकस्यैव ईश्वरस्य अव्ययपुरुषस्य रसोदञ्चनात् अनन्ताः अंशभूताः इमे अव्ययपुरुषाः प्रादुर्भवन्ति। तेषां च येषाम् एव ईश्वरस्य अव्ययः एव। नाम बहवः जीवाः सर्वेपि च ईश्वरस्य अंशाः एव। सर्वेषाम् येषां जीव अवयवपुरुषाणां निलयनं भवति। तदेव उक्तं मुण्डकोपनिषदि गताः कला पञ्चदश प्रतिष्ठा देवाश्च सर्वे प्रतिदेवतासु कर्माणि विज्ञानमयश्च आत्मा परे व्यये सर्वम् एकी भवन्ति। यथा नद्यः स्यन्दमानाः समुद्रे अस्तं गच्छन्ति नामरूपे विहाय तदा विद्वान् नामरूपाद् विमुक्तिः परात्परं पुरुषं वैति दिव्यम्। ब्रह्मविदाप्नोति परं परमात्मानम् आश्रित्य परमात्मा भवति। ब्रह्मवेद ब्रह्मैव भवति। विभुः एकः एव जीवात्मा वेदान्तदर्शने। परमात्मा एक एव, पुरुषः जीवात्मा। जीवात्मा परमात्मनोः पृथक्सिद्ध्यनर्हरूप सम्बन्धः विद्यते इति विशिष्टाद्वैत सिद्धान्ते विद्यते। अस्मिन् सिद्धान्ते अस्मिन् ग्रन्थे विशिष्टाद्वैत परामर्शः न कृतः। प्रत्यगात्मा शरीरकात्मा चेति ईश्वरः जीवः। ईश्वरम् आश्रित्य एव जीवः विद्यते। यथा क्षेत्रं विहाय वृक्षः अस्ति, क्षेत्रं विहाय वृक्षः न जीवति। वृक्षं विहाय शाखा न जीवति। शाखां विहाय फलं न जीवति। तद्वदेव च परमात्मानं विहाय जीवः न जीवति। परमात्मानम् आश्रित्यैव जीवः जीवति। तदा जीवात्म परमात्मनोः पृथक्सिद्ध्यनर्ह सम्बन्धः विद्यते। अतः परमात्मानम् आश्रित्यैव सर्वदा जीवः विद्यते। ईश्वरः सर्वभूतानां हृद्देशे अर्जुन तिष्ठति इति स्मरणात् परमात्मा एव जीवात्मनि अंतर्यामी रूपेण विद्यते इति ज्ञातव्यम्। तमेतमेकं जीवं वेदान्तिनः पश्यन्ति। अत एव जीवेषु सर्वेष्वपि परमात्मा एक एव अस्ति इति कारणात् जीवः एक एव इति वेदान्तिनः वदन्ति। एक एव आत्मा बहुधा समिद्धः रूपं रूपं प्रतिरूपो बभूव। राजगोलोचन महोदयैः एते श्लोकाः सर्वेपि सम्यक् पठिताः। एतेषां सारः कः इत्युक्ते परमात्मा एक एव। एवमेव प्रतिशरीरं भिन्नः। प्रतिशरीरं द्वेधा सन्निधत्ते, जीवात्मा जीवात्मनि अपि परमात्मा। प्रकृतिः जीवात्मनः शरीरं भवति पांचभौतिकदेहवत्। पांचभौतिकदेहस्य आत्मा जीवः, जीवस्य अंतरात्मा परमात्मा इति तत्र तात्पर्यं भवति।
प्रतिशरीर भिन्नो अनेकः पुरुषः जीवात्मा सांख्यदर्शने सांख्यदर्शने कथं वदन्ति जन्मादि व्यवस्थातः पुरुषबहुत्वम् इति सांख्यसूत्रमपि विद्यते बहवः पुरुषाः सन्ति इति पुरुषः सांख्यदर्शने पुरुष एव देवः देवः इति परमात्मा इति प्रत्येकं सांख्यदर्शने नास्ति परन्तु सांख्यदर्शने पुरुषः एव परमात्मा इति तद्वद् मन्यन्ते आत्मादि अवस्थातः पुरुषबहुत्वम् इति जननमनकारणानां प्रतिनियमात् अयुगपत् प्रवृत्तेश्च पुरुषबहुत्वं सिद्धं त्रैगुण्य विपर्यायाच्च इति सांख्यकारिकायाम् ईश्वरकृष्णेन प्रतिपादितम् सगुण आत्मा प्रजापतिः वैशेषिकदर्शने सगुणः इत्युक्ते परमात्मा गुणसहितः अनन्तकल्याणगुणसहितः यदा निर्गुणशब्देन हेयगुणरहितः इत्युक्तः अत्र सगुणशब्देन ज्ञानशक्ति बल ऐश्वर्य वीर्य तेज इत्यादि कल्याण अनन्तकल्याण परिपूर्णः परमात्मा सगुण आत्मा प्रजापतिः वैशेषिकदर्शने इत्युच्यते अथायं पुरुष आत्मा मूर्तामूर्तसमुच्चयवशात् प्राणेन प्रकृत्या पशुभिः गुणैश्च उपेतः प्रजापतिः आत्मा भवति बुद्ध्या सुखदुःखाभ्याम् इच्छाद्वेषाभ्यां धर्माधर्माभ्यां प्रयत्नेन च गुणेन उपेतः प्रतिपद्यते स एष सगुण आत्मा वैशेषिकशास्त्रार्थः कणादस्य वैशेषिकदर्शने एवं प्रकारेण प्रतिपद्यते सत्य प्रजापतिः आत्मा शैवोपासनायां माहेश्वरदर्शने इति माहेश्वरशास्त्रार्थः स्वतन्त्रः महेश्वरः एव परमात्मा इति माहेश्वरदर्शने उक्तम् इति वदति यज्ञप्रजापतिः आत्मा वैष्णवोपासनायां भागवतदर्शने वैष्णवोपासनायां नाम विष्णुः एव एष सर्वभूतान्तरात्मा अपहतपाप्मा दिव्यो देवः एको नारायणः विष्णोः सकाशादुद्भूतं जगत् तत्रैव च स्थितम् परम तज्जलानिति शान्त उपासीता इति श्रुतिः नाम परमात्मनः जायते परमात्मनि एव स्थीयते परमात्मनि एव लीयते अतः जलानिति शान्त उपासीता इति यज्ञो वै विष्णुः यज्ञशब्दस्य अर्थः विष्णुः इति आत्मोपि यज्ञोः आत्मोपास्यः सप्रकृतिकः नाम स्त्रिया सह सीनः सर्वदा लक्ष्म्या सह स्थितः विष्णुः अक्षरः भागवतशास्त्रार्थः एवं शिवो अपि अग्निः सोमाक्षरः शैवाद्युपासकशास्त्रार्थः एवं प्रकारेण पंडितो मधुसूदन ओझा महोदयानां दर्शनग्रन्थे शिवः विष्णुः इत्यादयः सर्वेपि नामानि बहूनि सन्ति परन्तु देवः एक एव इत्यभिप्रायः स्वीकरणीयः विराट प्रजापतिः आत्मा लौकायत दर्शने लोकायत चार्वाकाः ये वदन्ति तेषां भावं तत्र विश्वं नाम आख्यायते विशतीति विश्वं नाम प्रविशति इति विश्वं तदैक्षता बहुस्यां प्रजा येति तस्थुष्ट्वा तदेवानुप्राविशत् इति श्रूयते उपनिषत्सु नाम सर्वं विसृज्य तस्मिन् स एव स्वयं प्रविश्य अन्तःप्रविश्य नामरूपे व्याकरवाणी इति व्यवहृतवान् अन्तःप्रविश्य सच्च अभवत् इति उपनिषत्सु श्रूयते खलु अतः विश्वं नाम परमात्मैव अत एव च विश्वं विष्णुरुषट्कारो भूतभव्य भवत्प्रभुः इत्यपि च अस्माभिः श्रूयते अत्र मुख्यात्मतत्त्वविरोधात् सर्वदर्शनानां सामञ्जस्य सिद्धिः एवं प्रकारेण दृष्टश्चेत्
इत्थं पंचसंस्थात्मनो दर्शने केवलं दृष्टिकोणो भिद्यते, भिन्न भिन्न अभिप्रायवत् श्रूयन्ते दृश्यन्ते च, न तु आत्मा भिद्यते। आत्मा एक एव। एकस्यैव आत्मनः संस्थाभेदात् भेदव्यवहार औचित्यात् सुष्ठु समञ्जसं कृतवन्तः। अस्मिन् संस्थाभेदात् आत्मनानात्व उपपत्त्या दर्शनशास्त्राणां विरोधाभास निरासः इति ब्रह्ममीमांसा ग्रन्थः समापितः। आहत्य अत्र सारः कः इत्युक्ते सम्यक् उक्तवन्तः। आत्मा अतीतः इति चार्वाकाः वदन्ति। ते एव लौकायितिकाः। लोकः एव विश्वप्रजापतिः आत्मा इति चार्वाकाः नाम नास्तिकः। आत्मोपासकाः नाम शैवाः पाशुपताः आहुः। स्वतन्त्रः ईश्वरः विराट प्रजापतिः आत्मा उपासकः इति। विश्वात्मोपासकाः इति वैष्णवाः भागवताः प्रकृतिस्थ ईश्वरः विराट प्रजापतिः आत्मा इति एतेपि उपासकाः एव। विकृतिपरः नाम अलौक्यः उलूकस्य रूपिणः औलूक्याः स्थानादयः वैशेषिकाः विशेषगुणाः विशेषगुणकः सत्यप्रजापतिः आत्मा इति कर्मवादी अयं वैशेषिकः। प्रकृतिपरः सांख्याः कपिलाः आधुनिक प्राधानिकाः नाम विकारान् प्रकरोति इति प्रधानमेव मुख्यं तत्त्वमिति सांख्यदर्शने। अतः प्राधानिकाः सप्रकृतिकः पुरुषः यज्ञप्रजापतिः आत्मा इति कर्मवादिनः एते प्रकृतिपराः सांख्याः। विश्वातीतः इति वेदान्तिनः उपनिषदः निर्विशेषः परात्मनः आत्मा इति ज्ञानवादी। एवं प्रकारेण संसूचितवन्तः पंडित मधुसूदन ओझा महोदयाः अस्मिन् ग्रन्थे। ब्रह्ममीमांसा इति वक्तव्यं। ब्रह्ममीमांसायां परस्पर विरोध परिहारः इति रूपेण मधुसूदन ओझा महोदयैः प्रतिपादितः शारीरिक विमर्शः। जगत्सर्वं शरीरं ते स्थैर्यन्ते वसुधातलम्। सर्वं च परमात्मनः शरीरं। यस्य आत्मा शरीरं, यस्य आकाश शरीरं, यस्य अग्नि शरीरं, यस्य शब्द शरीरं, सर्वं च परमात्मनः शरीरं। परमात्मा शरीरी इति एवं प्रकारेण शारीरिक विमर्शः इत्युक्ते सर्वं च परमात्मनः शरीरं, परमात्मा शरीरी, जीवात्मनः आत्मा परमात्मा। एवं प्रकारेण शारीरिक मीमांसा भाष्यम् इति यदस्ति तस्य विमर्शनं कुर्वन्तः शारीरिक विमर्शः इति नाम दत्तवन्तः इति संसूच्य विरमामि।